नित्यक्लिन्नाय नमः। निर्वमाय नमः। निर्वाणसकलाय नमः। नित्यागणिकारूपाय नमः। ओम प्रभारूपाय नमः। ओम प्रसिद्धाय नमः। ओम परमेश्वर्यै नमः। ओम मूलप्रकृत्यै नमः। ओम अव्यक्ताय नमः। व्यक्ताव्यक्तस्वरूपिण्यै नमः। व्यापिन्यै नमः। ओम विविधागाराय नमः। विद्याविद्यास्वरूपिण्यै नमः। ओम महाकामेजनेन कुमुदाह्लादकौमुद्यै नमः। भक्तार्णवाभेदभानुमद्भानुसन्तत्यै नमः। ओम शिवदूत्यै नमः। ओम शिवाराध्यायै नमः। ओम शिवमूर्त्यै नमः। ओम शिवङ्कर्यै नमः। ओम शिवप्रियायै नमः। ओम शिवपरायै नमः। ओम शिष्टेष्टायै नमः। ओम शिष्टपूजितायै नमः। ओम अप्रमेयायै नमः। ओम सप्रकाशायै नमः। ओम मनोबाधामगोदर्यै नमः। ओम शिक्षज्ञै नमः। ओम चेतनारूपायै नमः। ओम जलदैत्यै नमः। ओम जलात्मिकायै नमः। ओम गायत्र्यै नमः। ओम व्याहत्यै नमः। ओम सन्ध्यायै नमः। ओम द्विजवन्दनजयविदायै नमः। ओम तस्मै नमः। ओम तुभ्यं नमः। ओम अय्यै नमः। पञ्चकोशान्तरस्थितायै नमः। ओम नित्यमहिम्ने नमः। ओम नित्ययौवनायै नमः। ओम मदजालिन्यै नमः। ओम मदगोणितरक्ताक्ष्यै नमः। ओम मदमाडलगण्डभुवे नमः। ओम चन्दनद्रवदिग्धाङ्ग्यै नमः। ओम चाम्पेयकुसुमप्रियायै नमः। ओम कुशलायै नमः। ओम गोमणागारायै नमः। ओम गुरुगुल्लायै नमः। ओम कुलेश्वर्यै नमः। ओम कुलकुण्डालयायै नमः। ओम गौलमार्गत्परिसेवितायै नमः। ओम कुमारगणनाथाम्बायै नमः। ओम तुष्ट्यै नमः। ओम पुष्ट्यै नमः। ओम मत्यै नमः। ओम नृत्यै नमः। ओम शान्त्यै नमः। ओम स्वस्तिमत्यै नमः। ओम कान्त्यै नमः। ओम नन्दिन्यै नमः। ओम विघ्ननाशिन्यै नमः। ओम तेजोवत्यै नमः। ओम धनेनायै नमः। ओम नवलाक्षी कामरूपिण्यै नमः। ओम मालिन्यै नमः। ओम हंसिन्यै नमः। ओम मात्रे नमः। ओम मलयाचलवासिन्यै नमः। ओम सुमुख्यै नमः। ओम नमः। ओम सुभ्रवे नमः। ओम शोभनायै नमः। ओम सुरनायकायै नमः। ओम कालकण्ठ्यै नमः। ओम कान्तिमत्यै नमः। ओम शोभिन्यै नमः। ओम सूक्ष्मरूपिण्यै नमः। ओम वज्रेश्वर्यै नमः। ओम वामदेव्यै नमः। ओम वयोवस्थाविवर्जितायै नमः। ओम सिद्धेश्वर्यै नमः। ओम सिद्धविद्यायै नमः। ओम सिद्धमात्रे नमः। ओम यशस्विन्यै नमः। ओम विद्युच्चक्रलयायै नमः। ओम आरक्तवर्णिन्यै नमः। ओम त्रिलोचनायै नमः। ओम खट्वाङ्गादिप्रहरणायै नमः। ओम वदनैकसमन्वितायै नमः। प्रियायै नमः। ओम त्वक्स्थायै नमः। ओम पशुलोकभयङ्कर्यै नमः। ओम अमृताय महाशक्तिसंवृतायै नमः। ओम डाकिनीश्वर्यै नमः। ओम अनाहताब्जनिलयायै नमः। ओम श्यामाभायै नमः। ओम वदनद्वयायै नमः। ओम सोज्जलायै नमः। ओम अक्षमालाय नमः। ओम रुधिरसंस्थितायै नमः। ओम गालराजाय नमः। विघ्नोदनप्रियायै नमः। महावीरेन्द्रवरदायै नमः। रागिण्यम्बास्वरूपिण्यै नमः। मणिपूराब्जनिलयायै नमः। ओम मदनत्रयसंयुतायै नमः। ओम वज्राजिकायुधोपेतायै नमः। ओम नामर्यादिभिरावृतायै नमः। ओम रक्तवर्णायै नमः। ओम मांसनिष्ठायै नमः। प्रीतमानसायै नमः। समस्तभक्तसुखदायै नमः। रूपिण्यै नमः। ओम साहिष्ठानां भुजगदायै नमः। ओम चतुर्भक्तमनोहरायै नमः। ओम सूराज्यादिसम्पन्नायै नमः। ओम पीतवर्णायै नमः। ओम अधिगर्वितायै नमः। ओम मेधानिष्ठायै नमः। मदप्रीतायै नमः। ओम बन्दिन्याय समन्वितायै नमः। ओम दद्यन्नासक्तहृदयायै नमः। ओम काकिनीरूपधारिण्यै नमः। ओम मूलाधाराम्बुजारूढायै नमः। ओम पञ्चभक्ताय नमः। ओम निखिले नमः नमः। भक्तोदनयुक्ताय नमः। ओम सागिन्यम्बास्वरूपिण्यै नमः। ओम आज्ञायक्राजनिलयायै नमः। ओम शुक्लवर्णाय नमः। ओम षडारणाय नमः। ओम मज्जासंस्थाय नमः। समन्विताय नमः। ओम हरिद्राण्यैकरसिकाय नमः। ओम हागिनीरूपधारिण्यै नमः। ओम सत्सुधरपद्मस्थाय नमः। ओम सर्ववर्णोपशोभिताय नमः। ओम सर्वायुधराय नमः। ओम शुक्लसंस्थिताय नमः। ओम सर्वतोमुख्यै नमः। सर्वोदनप्रीतिताय नमः। ओम यागिन्यम्बास्वरूपिण्यै नमः। ओम स्वाहाय नमः। ओम स्वधाय नमः। ओम ममत्यै नमः। ओम मेधाय नमः। ओम श्रुत्यै नमः। ओम स्मृत्यै नमः। ओम अनुत्तमाय नमः। ओम पुण्यकीर्त्यै नमः। ओम पुण्यलभ्याय नमः। ओम पुण्यश्रवणकीर्तनाय नमः। ओम पुलोमजार्चिताय नमः। ओम बन्धमोचन्यै नमः। ओम बन्धुरालकाय नमः। ओम विमर्शरोपिण्यै नमः। ओम विद्यायै नमः। ओम वेदाय जगत्प्रथमे नमः। ओम सर्वव्याधिप्रशमन्यै नमः। सर्वमृत्युनिवारिण्यै नमः। ॐ अग्रगण्याय नमः। वन्द्यरूपाय नमः। ॐ कात्यायन्यै नमः। कालाञ्जय नमः। ॐ कमलाजनसेविताय नमः। ॐ दाय नमः। ॐ दारमेकुसुमप्रभाय नमः। ॐ मृगाक्ष्यै नमः। ॐ मोहिन्यै नमः। ॐ मुख्याय नमः। ॐ मृणान्यै नमः। ॐ मित्ररूपिण्यै नमः। ॐ नित्यतुप्ताय नमः। ॐ भक्तहृदय नमः। ॐ नेन्द्रियै नमः। ॐ निखिलेश्वर्यै नमः। ॐ मैत्र्यादिवासनालभ्याय नमः। ॐ महाप्रणयदाक्षिण्यै नमः। ॐ मरायत्यै नमः। ॐ मराळिस्थाय नमः। ॐ प्रज्ञानगणरूपिण्यै नमः। ॐ माद्रीबाणारसाय नमः। ॐ मत्ताय नमः। ॐ माधुरावरणरूपिण्यै नमः। नमः। ॐ मृणालमधुतोरणदाय नमः। महानय्याय नमः। ॐ दयामूर्त्यै नमः। ॐ महासाम्राज्यधारिण्यै नमः। ॐ आत्मविद्याय नमः। ॐ महाविद्याय नमः। ॐ श्रीविद्याय नमः। ॐ कामदेविदाय नमः। ॐ श्रीगौराक्षरे विद्याय नमः। ॐ त्रिकोटाय नमः। ॐ गौरमौडिकाय नमः। ॐ कटाक्षयङ्करे भूतकमलाकोटिसेविताय नमः। ॐ जलस्थिताय नमः। ॐ चन्द्रनिभाय नमः। ॐ भारस्ताय नमः। ॐ इन्द्रवनप्रभाय नमः। ॐ हृदयस्थाय नमः। ॐ रविप्रख्याय नमः। ॐ त्रिकोणान्तरदीपिकाय नमः। ॐ दाक्षायण्यै नमः। ॐ दैत्यान्द्रियै नमः। ॐ दक्षयज्ञविनाशिन्यै नमः। ॐ दरान्दोर्दीर्घाख्यै नमः। ॐ दरासोज्जलन्मुख्यै नमः। ॐ गुरुमूर्त्यै नमः। ॐ गुणनिधये नमः। ॐ गोमात्रे नमः। ॐ गोजन्मभुवे नमः। ॐ देवेश्यै नमः। ॐ दण्डनीतिस्थाय नमः। ॐ प्रतिमुख्यादादिमण्डलपूजिताय नमः। कलात्मिकाय नमः। कलानाथाय नमः। ॐ परमाय नमः। भावनावृत्यै नमः। ॐ दिव्यविग्रहाय नमः। ॐ क्लीङ्गार्यै नमः। ॐ केवलाय नमः। ॐ गुह्याय नमः। ॐ कैवल्यवरायण्यै नमः। ॐ त्रिपुराय नमः। ॐ जगद्वन्द्याय नमः। ॐ त्रिमूर्त्यै नमः। ॐ तेजस्वर्यै नमः। ॐ त्र्यक्षर्यै नमः। ॐ दिव्यगन्धाढ्याय नमः। ॐ सिन्दूरतिलकाञ्चिताय नमः। ॐ उमायै नमः। ॐ शैलेन्द्रतनयाय नमः। ॐ गौर्यै नमः। ॐ सुन्दर्वदेविताय नमः। ॐ विश्वगर्भाय नमः। स्वर्णगर्भाय नमः। आवरदाय नमः। ॐ मागधीश्वर्यै नमः। तद्रूपधारिण्यै नमः। ॐ अष्टमूर्त्यै नमः। मुदाजयत्र्यै नमः। ॐ लोकयात्राविरण्यै नमः। ॐ एकाकिन्यै नमः। ॐ भूमरूपाय नमः। ॐ निर्द्वैताय नमः। ॐ दैतवर्जिताय नमः। ॐ अन्नदाय नमः। ॐ मधुदाय नमः। ॐ वृद्धाय नमः। ॐ ब्रह्मात्मैक्यस्वरूपिण्यै नमः। ॐ बृहत्यै नमः। ॐ ब्राह्मण्यै नमः। ॐ ब्राह्म्यै नमः। ॐ ब्रह्मानन्दाय नमः। ॐ बलिप्रियाय नमः। ॐ भासारूपाय नमः। ॐ बृहत्सेनाय नमः। ॐ भवाभाववर्जिताय नमः। ॐ सुखाराध्याय नमः। ॐ शुभकर्यै नमः। ॐ शोभनादुलभागत्यै नमः। ॐ राजराजेश्वर्यै नमः। ॐ राजदायिन्यै नमः। ॐ राजवल्लभाय नमः। ॐ राजकृपाय नमः। राजपीठनिराश्रिताय नमः। ॐ गोजनाथाय नमः। ॐ चतुरङ्गबलेश्वर्यै नमः। ॐ साम्राज्यदायिन्यै नमः। तद्रूपधारिण्यै नमः। ॐ अष्टमूर्त्यै नमः। मुदाजयत्र्यै नमः। ॐ लोकयात्राविरण्यै नमः। ॐ एकाकिन्यै नमः। ॐ भूमरूपाय नमः। ॐ निर्द्वैताय नमः। ॐ दैतवर्जिताय नमः। ॐ अन्नदाय नमः। ॐ मधुदाय नमः। ॐ वृद्धाय नमः। ॐ ब्रह्मात्मैक्यस्वरूपिण्यै नमः। ॐ बृहत्यै नमः। ॐ ब्राह्मण्यै नमः। ॐ ब्राह्म्यै नमः। ॐ ब्रह्मानन्दाय नमः। ॐ बलिप्रियाय नमः। ॐ भासारूपाय नमः। ॐ बृहत्सेनाय नमः। ॐ भवाबालरूपिण्यै नमः। ॐ गुरुप्रियाय नमः। ॐ रत्नाय नमः। सर्वतन्त्रेश्यै नमः। ॐ दक्षिणामूर्तिरूपिण्यै नमः। ॐ सनकादिसमाराध्याय नमः। शिवज्ञानप्रदायिन्यै नमः। ॐ चित्कलाय नमः। ॐ आनन्दकलिकाय नमः। ॐ प्रेमरूपाय नमः। ॐ मृगङ्कर्यै नमः। ॐ प्रीताय नमः। ॐ नन्दिविद्याय नमः। ॐ मण्डेश्वर्यै नमः। नमः। ॐ मुक्तिदाय नमः। ॐ मुक्तिरूपिण्यै नमः। ॐ नास्यप्रियाय नमः। ॐ लयकर्यै नमः। ॐ लज्जाय नमः। ॐ ब्रह्मादिवन्दिताय नमः। ॐ भवदावसदावृष्ट्यै नमः। ॐ भावारण्यादमानाय नमः। ॐ दौर्भाग्यदौलवातूलाय नमः। ॐ जराद्वान्दर्वप्रभाय नमः। ॐ भाग्याब्जचन्द्रिकाय नमः। ॐ भक्तैत्यगणागणाय नमः। ॐ रोगपर्वतसम्बोल्यै नमः। गुणारिकाय नमः। ॐ महेश्वर्यै नमः। ॐ महाकायै नमः। ॐ महाग्रादाय नमः। ॐ महाजनाय नमः। ॐ आभरणाय नमः। ओं चण्डिकाय नमः ओं चण्डमुण्डासुरनिषिन्यै नमः ओं क्षराक्षरात्मिकाय नमः सर्वलोकेश्यै नमः ओं विश्वधारिण्यै नमः सर्वर्गदात्रे नमः ओं त्र्यम्बकाय नमः ओं त्र्यम्बकाय नमः ओं त्रिगुणात्मिकाय नमः स्वर्गापवर्गदाय नमः ओं शुद्धाय नमः ओं दिवापुष्पिमावृत्यै नमः ओं ओजोवत्यै नमः ओं त्रिधराय नमः ओं यज्ञरूपाय नमः ओं प्रियव्रताय नमः ओं द्राराध्याय नमः ओं द्रादर्शाय नमः ओं पाणरेगुसमप्रियाय नमः ओं मात्यै नमः ओं मेरुनिलयाय नमः ओं मन्दारसमप्रियाय नमः ओं वीराराध्याय नमः ओं विराड्रूपाय नमः ओं विश्वनाय नमः ओं विश्वदामुख्यै नमः ओं वैद्यग्रूपाय नमः ओं परागाजाय नमः ओं प्राणदाय नमः ओं प्राणरूपिण्यै नमः मार्ताण्डभैरवाराध्याय नमः ओं त्रिपुरेश्यै नमः ओं जयत्सेनाय नमः ओं परापराय नमः ओं सत्यज्ञानानन्दरूपिण्यै नमः ओं रामरत्सपराय नमः ओं गवर्धिन्यै नमः ओं रामाराय नमः ओं कामदुहे नमः ओं कामरूपिण्यै नमः ओं कराणदये नमः ओं काव्यकराय नमः ओं रदज्ञाय नमः ओं रसदेवतये नमः ओं पुष्टाय नमः ओं पुरातनाय नमः ओं पूज्याय नमः ओं पुष्कराय नमः ओं पुष्कराक्षराय नमः ओं भरत्मयधाम्ने नमः ओं भरत्मयधाम्ने नमः ओं परमाणवे नमः ओं परात्पराय नमः ओं बाजास्ताय नमः बाजान्द्रे नमः ओं परमन्द्रविभेदन्द्रे नमः प्राणदात्र्यै नमः ओं मञ्जायद्वीतरूपिण्यै नमः ओं विजृङ्गराय नमः ओं विविक्तस्थाय नमः ओं वीरमात्रे नमः ओं यत्प्रसवे नमः ओं मुकुन्दाय नमः ओं मुक्तिनिलयाय नमः ओं मोहविग्रहरूपिण्यै नमः ओं पावज्ञाय नमः ओं भवप्रवृत्तिन्यै नमः ओं छन्दस्साराय नमः ओं शास्त्रधाराय नमः ओं मन्दधाराय नमः ओं दलोदर्यै नमः ओं उदारकीर्तये नमः ओं उद्दामवैभवाय नमः ओं अन्नरूपिण्यै नमः ओं जन्ममृत्युजनविश्रान्तिदायिन्यै नमः ओं सर्वोपरिद्गुष्टाय नमः ओं दानदीतकलात्मिकाय नमः ओं गम्भीराय नमः ओं गगनान्तस्थाय नमः ओं अर्विदाय नमः ओं गालोलपाय नमः ओं कल्पनारहिताय नमः ओं गास्ताय नमः मगान्ताय नमः गान्धार्थविग्रहाय नमः ओं कामकेतरङ्गिताय नमः ओं गणकनकटाङ्गाय नमः ओं लीलाविग्रहाय नमः ओं मदाय नमः क्षयविनिर्मुक्ताय नमः ओं मुग्धाय नमः ओं क्षिप्रप्रसादिन्यै नमः ओं अन्तर्मुक्तमाराध्याय नमः ओं बहिर्मुक्तदुर्लभाय नमः ओं त्रय्यै नमः ओं त्रिवर्गनिलयाय नमः ओं नित्याय नमः ओं निरामयाय नमः ओं निरालम्बाय नमः स्वात्मारामाय नमः ओं सुरादत्यै नमः ओं धनधान्यवर्धिन्यै नमः ओं विप्रप्रियाय नमः ओं विप्ररूपाय नमः ओं विश्वभ्रमणकारिण्यै नमः ओं विश्वक्रादाय नमः ओं विद्रुमाभाय नमः ओं वैष्णव्यै नमः ओं विष्णुरूपिण्यै नमः ओं अयोनये नमः ओं योनिनिलयाय नमः ओं गूढस्थाय नमः ओं कुलरूपिण्यै नमः ओं वीरगोष्ठीप्रियाय नमः ओं वीराय नमः ओं नैष्कर्म्याय नमः ओं नादरूपिण्यै नमः ओं विज्ञानकरणाय नमः ओं कल्याय नमः ओं विदग्धाय नमः ओं महेन्द्रवादनाय नमः ओं तत्त्वाधिकाय नमः ओं तत्त्वमय्यै नमः तत्त्ववर्धस्वरूपिण्यै नमः रामाप्रियाय नमः ओं राम्याय नमः ओं साजीवगुणमिन्यै नमः ओं सव्यापसर्वमार्गस्थाय नमः ओं सर्वाभरणविद्धारिण्यै नमः ओं सुताय नमः ओं स्वामधुराय नमः ओं धीराय नमः ओं धीरसमर्चिताय नमः ओं निधन्यार्गतमाराध्याय नमः सुदायिताय नमः सुदाय नमः तरुणायत्यपाटनाय नमः दक्षिणादक्षिणाराध्याय नमः दरत्मेर्मुखाम्बुजाय नमः गौलिन्यै नमः नमः ओं स्तोत्रप्रियाय नमः ओं सुधिमत्यै नमः ओं सुधिदं सुतवैभवाय नमः ओं मनस्विन्यै नमः ओं मानवत्यै नमः ओं महेश्यै नमः ओं मङ्गलावत्यै नमः ओं विश्वमात्रे नमः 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 ओं नमोदाय नमः ओं परामोदाय नमः ओं मनोमय्यै नमः ओं यमकेश्यै नमः नमः ओं वज्रिण्यै नमः ओं वामकेश्वर्यै नमः ओं पञ्चयज्ञप्रियाय नमः पञ्चप्रेतन्यै नमः पञ्चम्यै नमः पञ्चभूतेश्यै नमः पञ्चपारिण्यै नमः ओं शाश्वत्यै नमः ओं शाश्वतैश्वर्याय नमः ओं धर्मदाय नमः शम्भुवाहिन्यै नमः। ओम धनसुदाय नमः ओम धन्याय नमः ओम धर्मिण्यै नमः ओम धर्मवर्धिन्यै नमः ओम लोकातीताय नमः ओम गुणातीताय नमः ओम सर्वातीताय नमः ओम समात्मिकाय नमः ओम बन्धुमप्रख्याय नमः ओम बालाय नमः ओम लीलाविनोदिन्यै नमः ओम सुमङ्गल्यै नमः ओम सुखकर्यै नमः ओम सुवेशाध्याय नमः ओम स्वादन्यै नमः स्वादन्यर्चनप्रीताय नमः ओम शोभनाय नमः ओम शुद्धमानसाय नमः ओम बिन्दुदर्पणसन्तुष्टाय नमः ओम पूर्वजाय नमः ओम त्रिपुराम्बिकाय नमः ओम दशमुद्रासमाराध्याय नमः हरे नमः ओम ज्ञानमुद्राय नमः ज्ञानगम्याय नमः ज्ञानज्ञेयस्वरूपिण्यै नमः ओम योनिमुद्राय नमः ओम त्रिकण्डयस्यै नमः अम्बाय नमः गौरवाय नमः अमरगाय नमः आत्मजारत्राय नमः राजातप्रदायिन्यै नमः अभ्यादाजयज्ञादाय नमः शरद्वादितरूपिण्यै नमः अव्यावरुणामूर्तये नमः महाभार्गवपीताय नमः ओम सर्वानुल्लङ्घ्ययातनाय नमः ओम श्रीचक्राजनयाय नमः ओम श्रीमत्त्रिपुरसुन्दर्यै नमः ओम श्रीशिवाय नमः ओम शिवशक्त्यैक्यरूपिण्यै नमः ओम ललिताम्बिकाय नमः। माणिक्यमौलिस्फुरत्ताराणायकशेखरास्मितमुखे मापे नमक्षारुहां माणिभ्यामलिपूर्णरत्नयुगं रक्तोत्पन्नं बिभ्रते सौम्यां रत्नगणपराम्बिकाम्। नमः वाक्यमार्दवर्त्यान्विताय नमः माणिक्यमुकुटाकारजानत्वे विराजिताय नमः नगोपरेक्षिप्तत्मरतो नाभजङ्गिकाय नमः गुडगुल्फाय नमः घोरवृक्षयत्नप्रपदान्विताय नमः नगदिलावण्यजयवदये नमः सर्वारुणाय नमः अनवद्याङ्गे नमः सर्वाभरणबाधुराय नमः शिवकामेश्वराङ्गस्थाय नमः शिवाय नमः महापद्माडवै संस्थाय नमः कदम्बवनवासिन्यै नमः सुधासागरमध्यस्थाय नमः कामाक्ष्यै नमः कामदायिन्यै नमः देवर्षिगणसङ्गादस्तोयमानात्मवैभवाय नमः मण्डासेनासमन्विताय नमः सम्पत्करै समारूढसिन्दुरविदाय नमः सारूढाय कोटिकोटिविरावृताय नमः चक्रराजरथारूढसर्वायुधपरिष्कृताय नमः केचक्ररथारूढमन्त्रिणे परिसेविताय नमः त्रिचक्ररथारूढदण्डनाथापुरस्कृताय नमः कालावारण्यकाक्षिप्तवन्यप्रागारमध्यगाय नमः मण्डजैन्यवदोद्युक्तविक्रमार्जिताय नमः नित्यापराक्रमाडोपनिरीक्षणसमुत्सुकाय नमः मण्डपुत्रवदोद्युक्तबालाविक्रमनन्दिताय नमः मन्त्रिण्यम्बाविरचितविशङ्गवदोषिताय नमः शुक्रप्राणहरणवाराहि वीरनन्दिताय नमः कल्पितश्रीगणेश्वराय नमः महागणेशनिर्भिन्नविघ्नयन्त्रप्राश्रिताय नमः मन्नासुरेन्द्रनिर्मुक्तशस्त्रप्रत्यस्तवर्षिण्यै नमः मङ्गलाङ्गलकात्मन्नजागृत्यै नमः महापाशुपदास्तानिर्दग्धासुरसैनिकाय नमः मङ्गामेश्वरास्त्रनिर्दग्धदण्डासुरसौर्णिकाय नमः महेन्द्राय नमः सन्दग्धकामसञ्जीवनौषध्यै नमः श्रीमद्बाबगौडैकस्वरूपमुखमङ्गलाय नमः नादकडिपर्यन्तमध्यगौडस्वरूपिण्यै नमः भागधारिण्यै नमः मूलमन्त्रात्मिकाय नमः मूलगुणत्रयकलेपराय नमः गुणामृतैकरसिकाय नमः गुणाङ्गनाय नमः गुणान्दस्थाय नमः गौरिण्यै नमः कुलयोगिन्यै नमः मकुलाय नमः समयान्दस्थाय नमः समयाचारतत्पराय नमः मूलाधारैकनिलयाय नमः ब्रह्मग्रन्थविवेदन्यै नमः मुनिपरान्द्रिताय नमः ओम विष्णुग्रन्थविवेदन्यै नमः महानायक्रान्तराळस्थाय नमः सहस्राम्बुजारूढाय नमः सासाराभिवर्षण्यै नमः दलिलदासमरुच्ये नमः चक्रापरसंस्थिताय नमः महायज्ञे नमः। ओं कुण्डलिन्यै नमः। ओं विषदन्तुतनीयस्यै नमः। भवान्यै नमः। भावनागम्याय नमः। नमः। मद्रप्रियाय नमः। मद्रमूर्त्यै नमः। भक्तसौभाग्यदायिन्यै नमः। भक्तिप्रियाय नमः। भक्तिम्याय नमः। भक्तिवश्याय नमः। भयावहाय नमः। जाम्भव्यै नमः। शारदाराध्याय नमः। सर्वाण्यै नमः। शर्मदायिन्यै नमः। शमन्यै नमः। ओं श्रीकर्यै नमः। ओं सात्व्यै नमः। ओं शरच्चन्द्रनिवारणाय नमः। निराधाराय नमः। निरञ्जनाय नमः। निर्लेपाय नमः। निर्मलाय नमः। नित्याय नमः। निराकाराय नमः। निराकुलाय नमः। निर्गुणाय नमः। निष्कलाय नमः। शान्ताय नमः। निष्कामाय नमः। निर्वप्लवाय नमः। नित्यमुक्ताय नमः। निर्विकाराय नमः। निष्प्रपञ्चाय नमः। निराश्रयाय नमः। नित्ययुद्धाय नमः। नित्यबुद्धाय नमः। निरवध्याय नमः। निरन्तराय नमः। निष्कारणाय नमः। निष्कलङ्गाय नमः। निर्वासये नमः। निरीश्वराय नमः। ओं नीरागाय नमः। ओं रागवदन्यै नमः। ओं निर्मदाय नमः। ओं मदनाशिन्यै नमः। ओं निश्चिन्ताय नमः। ओं निरहङ्काराय नमः। ओं निर्मोहाय नमः। मोहनाशिन्यै नमः। ओं निर्ममाय नमः। ममदान्द्रियै नमः। निष्पापाय नमः। ओं पावनाशिन्यै नमः। निष्क्रोधाय नमः। ओं क्रोधमन्ये नमः। निर्वाय नमः। रावणाशिन्यै नमः। निःसंशयाय नमः। संशयज्ञे नमः। भवनाशिन्यै नमः। निर्विकल्पाय नमः। निराबाधाय नमः। निर्भेदाय नमः। भेदनाशिन्यै नमः। निर्नाशाय नमः। मृत्युमदन्यै नमः। निष्क्रियाय नमः। निर्परिग्रहाय नमः। निस्तुलाय नमः। नीलशिखराय नमः। निरमायाय नमः। नित्याय नमः। दुर्लभाय नमः। दुर्गमाय नमः। दुःखन्ति नमः। सुखप्रदाय नमः। दुष्टदूराय नमः। दुराचारशमन्ये नमः। दोषवर्जिताय नमः। सर्वज्ञाय नमः। सान्धकरुणाय नमः। समानाजगवर्जिताय नमः। सर्वशक्तिमय्यै नमः। सर्वमङ्गलाय नमः। सद्गतिप्रदाय नमः। सर्वेश्वर्यै नमः। सर्वमय्यै नमः। सर्वमन्त्रस्वरूपिण्यै नमः। सर्वयन्त्रात्मिकाय नमः। सर्वयन्त्ररूपाय नमः। मनोन्मन्यै नमः। माहेश्वर्यै नमः। महादेव्यै नमः। महालक्ष्म्यै नमः। मृणप्रियाय नमः। महारूपाय नमः। महापूज्याय नमः। महापादकनाशिन्यै नमः। महामायाय नमः। महादत्ताय नमः। महादैत्यै नमः। महारत्यै नमः। महाभोगाय नमः। महैश्वर्याय नमः। महावीर्याय नमः। महाबलाय नमः। महाबुद्धये नमः। महासिद्धये नमः। महायोगेश्वरेश्वर्यै नमः। महातन्त्राय नमः। महामन्त्राय नमः। महायन्त्राय नमः। महाधनाय नमः। महाराजकुमाराध्याय नमः। महाभैरवभूषाय नमः। महेश्वर महाकल्प महादानवदाक्षिण्यै नमः। महेश्वर नमः। महात्रिपुरसुन्दर्यै नमः। महासुपराध्याय नमः। जयशशिकलामय्यै नमः। महाशशिकोटियोगिनी गणसेविताय नमः। चन्द्रविद्याय नमः। चन्द्रमण्डलमध्यगाय नमः। चारुरूपाय नमः। चारुवासाय नमः। चारुचन्द्रकलाधराय नमः। जराजरजगन्नाथाय नमः। चक्राजनकेतनाय नमः। पार्वत्यै नमः। पद्मनयनाय नमः। पद्मनाभप्रभाय नमः। पञ्चप्रेदासनाधीनाय नमः। पञ्चब्रह्मस्वरूपिण्यै नमः। चिन्मय्यै नमः। परमानन्दाय नमः। विज्ञानगणरूपिण्यै नमः। ध्यानध्यातुर्ध्येयरूपाय नमः। ओं धर्माधर्मविवर्जिताय नमः। ओं विश्वरूपाय नमः। जागरण्यै नमः। ओं स्वान्त्यै नमः। ओं दयेदात्मिकाय नमः। ओं सुप्ताय नमः। ओं प्राज्ञात्मिकाय नमः। ओं तुर्याय नमः। ओं सर्वावस्थाविवर्जिताय नमः। ओं सृष्टिकर्त्यै नमः। ओं ब्रह्मरूपाय नमः। ओं गोप्त्र्यै नमः। ओं गोविन्दरूपिण्यै नमः। ओं संहारण्यै नमः। ओं रुद्ररूपाय नमः। निरोधानकर्यै नमः। ओं ईश्वर्यै नमः। ओं सदाशिवाय नमः। वरक्रादाय नमः। ओं मञ्जुरायणाय नमः। भानुमण्डलमध्यस्थाय नमः। भैरव्यै नमः। ओं भगमालिन्यै नमः। पद्मासनाय नमः। ओं भगवत्यै नमः। ओं पद्मसोदर्यै नमः। ओं मेजन्मिषात्पन्नयवन्नवनावल्यै नमः। सहस्रीर्षवदनाय नमः। सहस्रपादे नमः। सहस्रपादे नमः। महाब्रह्मकीटजनन्यै नमः। अरुणाश्रमपितायिन्यै नमः। अरुणाज्ञारोपणिगमाय नमः। ओं पुण्यापुण्यफलप्रदाय नमः। ओं श्रुतिश्रीमन्तसिन्धूरे कुतपादाद्भुतोलिकाय नमः। ओं श्रीकृष्णमौक्तिकाय नमः। मुरार्धप्रदाय नमः। ओं पूर्णाय नमः। ఓం భోగిన్యై నమః ఓం భువనేశ్వర్యై నమః ఓం అంబికాయై నమః వనాదనదనాయ నమః హరిబ్రహ్మేంద్ర దేవతాయ నమః నారాయణ్యై నమః నాదరూపాయ నమః వజ్రాయ నమః ఓం హ్రీంగార్యై నమః ఓం శ్రీమత్యై నమః ఓం హృద్యాయ నమః ఓం హేయపాదేయ వజితాయ నమః ఓం రాజరాజార్జితాయ నమః ఓం రాజ్ఞే నమః ఓం రమ్యాయ నమః ఓం రాజీవలోచనాయ నమః ఓం రంజన్యై నమః ఓం రమణ్యై నమః ఓం రస్యాయ నమః ఓం రణకింకిణిమేఖలాయ నమః ఓం రమాయ నమః ఓం రాగేంద్రవదనాయ నమః ఓం రథరూపాయ నమః హరిప్రియాయ నమః నమః ఓం రాక్షసాజ్ఞే నమః మనోనలంబడాయ నమః కామ్యాయ నమః కామగణారూపాయ నమః కదంబగుదుమప్రియాయ నమః కళ్యాయ నమః జగదిగంధాయ నమః కరుణాసాగరాయ నమః గణావత్యై నమః గణారూపాయ నమః గణానందాయ నమః కాదంబరీప్రియాయ నమః వరదాయ నమః వామనయనాయ నమః మారుణిమదవిప్రాయ నమః మిశ్రాదికాయ నమః వేదవేద్యాయ నమః వింధ్యాచరనివాసిన్యై నమః విధాత్ర్యై నమః వేదజన్యై నమః విష్ణుమాయాయ నమః వ్యాసిన్యై నమః క్షేత్రస్వరూపాయ నమః క్షేత్రస్యై నమః క్షేత్రక్షేత్రజ్ఞపాలిన్యై నమః క్షేత్రవినిర్ముక్తాయ నమః క్షేత్రభారతమర్చితాయ నమః విజయాయ నమః ఓం విమలాయ నమః ఓం మంద్యాయ నమః ఓం మందాజనవత్సరాయ నమః ఓం వాగ్వాదిన్యై నమః ఓం వామకేశ్యై నమః మణిమండలవాదిన్యై నమః భక్తిమత్కల్పలతికాయ నమః ఓం పశుపాశమోచన్యై నమః సమ్రదాయ నమః ప్రవర్తికాయ నమః సంతప్తసమాహ్లాదనచంద్రికాయ నమః తరుణ్యై నమః దాపసారాధ్యాయ నమః నర్మద్యాయ నమః నమోపహాయ నమః సర్వదక్షార్థాయ నమః హృదయకరరూపిణ్యై నమః బ్రహ్మానందత్యై నమః ఓం పరాయై నమః ఓం ప్రత్యక్షరూపాయ నమః ఓం పశ్యంత్యై నమః ఓం బలదేవతాయై నమః ఓం మధ్యమాయై నమః ఓం వైఖరీరూపాయ నమః ఓం భక్తమానసంశయాయ నమః ఓం కామేశ్వరప్రాణాఢ్యై నమః ఓం గుజజ్ఞాయ నమః ఓం కామభూతాయ నమః ఓం శృంగారసంపూర్ణాయ నమః జయాయ నమః దానందరస్థితాయ నమః ఓం జ్ఞానపినిలయాయ నమః ఓం బిందుమండలవాసిన్యై నమః ఓం రోయాక్రమారాధ్యాయ నమః ప్రార్థనపనర్పితాయ నమః సత్యప్రదాయిన్యై నమః ఓం విశ్వదాక్షిణ్యై నమః సాక్షివర్జితాయ నమః నిరంగదేవతాయుక్తాయ నమః షాడ్గుణ్యపరిపూరితాయ నమః నిత్యక్లిన్నాయ నమః నిర్మమాయ నమః నిర్వాణసుఖదాయిన్యై నమః నిత్యాజోడశికారూపాయ నమః శ్రీకంఠార్థశరీరిణ్యై నమః మృపావత్యై నమః మృపారూపాయ నమః ఓం ప్రసిద్ధాయ నమః పరమేశ్వర్యై నమః ఓం మూలప్రకృత్యై నమః ఓం అవ్యక్తాయ నమః ఓం వ్యక్తావ్యక్తస్వరూపిణ్యై నమః ఓం వివిధాకారాయ నమః ఓం విద్యాయ నమః ఓం మహాకామేశనేన కుముదాహ్లాదకౌముద్యై నమః భక్తానందమోభేదభానుపద్మానందత్యై నమః శివదూత్యై నమః శివారాధ్యాయ నమః శివమూర్త్యై నమః శివంకర్యై నమః శివప్రియాయ నమః శివనాయ నమః ఓం సిద్ధేస్తాయ నమః ఓం సిద్ధభూషితాయ నమః ఓం అప్రమేయాయ నమః సుప్రకాశాయ నమః మనోవాదామవదనాయ నమః సిద్ధజ్ఞై నమః చేతనారూపాయ నమః జనయై నమః జనాత్మికాయ నమః ఓం గాయత్ర్యై నమః ఓం వ్యాహుత్యై నమః ఓం సంధ్యాయ నమః నిజబంధనసేవితాయ నమః నత్వాదనాయ నమః ఓం తస్మై నమః ఓం దుభ్యం నమః మయ్యే నమః పంచకోశానరస్థితాయ నమః నిత్యమహిమ్నే నమః యౌవనాయ నమః మదారణ్యై నమః మయోనిదక్తాక్ష్యై నమః మదవాడరండభవే నమః చందనద్రవదిగ్ధాంగీ నమః జాంబేకుసుమప్రియాయ నమః ఓం కుశలాయ నమః ఓం గోమనాకారాయ నమః ఓం గురుగుల్లాయ నమః కులేశ్వర్యై నమః కులగుండాలయాయ నమః గౌలమార్గతత్ప్రదేవితాయ నమః కుమారగణనాథాంబాయ నమః ఓం దుష్ట్యై నమః ఓం పుష్ట్యై నమః ఓం మత్యై నమః ఓం నృత్యై నమః ఓం శాంత్యై నమః ఓం సత్యమత్యై నమః ఓం కాంత్యై నమః ఓం నందిన్యై నమః ఓం విఘ్ననాశిన్యై నమః ఓం తేజోవత్యై నమః ఓం ధనేనాయ నమః ఓం లలాక్షీకామరూపిణ్యై నమః మాలిన్యై నమః ఓం నమః ఓం నమః మలయాజలవాదిన్యై నమః ఓం సుముఖ్యై నమః నళిన్యై నమః సుప్రభే నమః శోభనాయ నమః ధరణాయకాయ నమః కాంతిమత్యై నమః శోభిన్యై నమః సూక్ష్మరూపిణ్యై నమః మధ్యేశ్వర్యై నమః ఓం వామదేవ్యై నమః వయోవత్సాయ వర్జితాయ నమః సిద్ధేశ్వర్యై నమః ఓం సిద్ధవిద్యాయ నమః సిద్ధమాత్రే నమః యశస్విన్యై నమః విరుద్ధకరణయాయ నమః. मार्गवर्णाय नमः त्रिलोचनाय नमः खट्वाङ्गात्पारणाय नमः मदनैकसमन्विताय नमः मायसान्नप्रियाय नमः भक्ताय नमः भजोगभयङ्कर्यै नमः अमृतादिमायसम्प्रदाय नमः अनीश्वर्यै नमः अनाथाचरणाय नमः श्यामाभाय नमः मदनत्रयाय नमः नंशोद्धराय नमः अक्षमालायतराय नमः उदरसंस्थिताय नमः गङ्गाराज्याय योगवृताय नमः सिद्धोदनप्रियाय नमः महावीरेन्द्रवरदाय नमः नागिन्यम्बास्वरूपिण्यै नमः मङ्गलदाय नमः नायोपेदाय नमः नामजातिविरावृताय नमः रक्तवर्णाय नमः मां धनिष्ठाय नमः प्राणप्रीतमानसाय नमः समस्तभक्तसुखदाय नमः अन्यम्बास्वरूपिण्यै नमः स्वादिष्टानां भुजगदाय नमः चतुर्वक्त्रमनोहनाय नमः संपन्नाय नमः वीरवर्णाय नमः अनिर्विदाय नमः मेधोष्टाय नमः मदप्रीताय नमः वन्दन्यासमन्विताय नमः अद्यन्नादक्तवदनाय नमः आग्नेयरूपधारिण्यै नमः मूलाधाराम्बुजारूढाय नमः मञ्जवक्त्राय नमः हस्तंस्थाय नमः अङ्कुशाप्रारणाय नमः वरदादिसेविताय नमः उद्बोधनादक्तयुक्ताय नमः सागिन्यम्बास्वरूपिण्यै नमः आज्ञायक्राब्जनयाय नमः शुक्लवर्णाय नमः चिराय नमः मज्जासंस्थाय नमः हंसवदे मुख्येक्तसमन्विताय नमः साय नमः हागिनीरूपधारिण्यै नमः सहस्रदलपद्मस्थाय नमः सर्ववर्णोपशोभिताय नमः सर्वायुधराय नमः शुक्लांस्थिताय नमः सर्वतोमुख्यै नमः सर्वोदनप्रीतयुक्ताय नमः यागिन्यं नमः स्वाहाय नमः सुधाय नमः सदाय नमः वेदाय नमः श्रुत्यै नमः स्मृत्यै नमः अनुत्तमाय नमः पुण्यकीर्त्यै नमः पुण्यलभ्याय नमः पुण्यश्रवणकीर्तनाय नमः नमोदाय नमः नमोदन्यै नमः अनुरागाय नमः विमर्शरूपिण्यै नमः विद्यायै नमः वेदाय नमः सर्वव्याधिप्रशमन्यै नमः सर्वमृत्युनिवारण्यै नमः अगण्याय नमः अयञ्जरूपाय नमः हरिकल्मजनान्यै नमः कात्यायन्यै नमः कालान्त्र्यै नमः कमलाक्षरजयविदाय नमः ताम्बूलपूरितमुख्यै नमः ताडमेकुसुमप्रियाय नमः मोहिन्यै नमः मुख्याय नमः मृणान्यै नमः मित्ररूपिण्यै नमः मित्रयुक्ताय नमः भक्तनिधये नमः निखिलेश्वर्यै नमः मैत्र्यादिवादनालभ्याय नमः महाप्रलयसाक्षिण्यै नमः माहित्यै नमः परानिष्ठाय नमः ज्ञानरूपिण्यै नमः माध्यमानानदाय नमः मत्ताय नमः मातृकावरणरूपिण्यै नमः महाकैलासनिलयाय नमः मृणानमोदोरदाय नमः मानीयाय नमः दयामूर्त्यै नमः महादाम्नादारिण्यै नमः आत्मविद्याय नमः महाविद्याय नमः श्रीविद्याय नमः कामदेविदाय नमः षोडशाक्षरे विद्याय नमः त्रिकोणाय नमः कामकोटिकाय नमः कटाक्षयङ्करीभूतकमलाकोटिसेविताय नमः सिद्धाय नमः चन्द्रनिर्माय नमः भारस्ताय नमः इन्द्रधनप्रभाय नमः उदयस्थाय नमः प्रज्ञाय नमः त्रिकोणान्तरदीपिकाय नमः ऐत्यान्त्यै नमः लक्ष्यैकविराजिन्यै नमः धनान्दोर्दीर्घाक्ष्यै नमः धनादोज्वलन्मुख्यै नमः गुरुमूर्त्यै नमः गणनिधये नमः गोमात्रे नमः गोजन्मभवे नमः देवेश्यै नमः गणनीतिस्थाय नमः प्रतिमन्मुख्यरागादिमण्डलबोधिताय नमः रात्मिकाय नमः प्राणाथाय नमः अव्यारोपविनोदिन्यै नमः सुचामरणमावाणी सव्यलक्षणदेविताय नमः आयुजज्ञै नमः अमेयाय नमः आत्मने नमः ब्रह्माण्डाय नमः विवेग्राय नमः क्रीङ्गार्यै नमः केवलाय नमः मुख्याय नमः ॐ केवल्यवदायिन्यै नमः त्रिपुराय नमः ॐ जगन्दिन्याय नमः त्रिमूर्त्यै नमः त्रिजयश्वर्यै नमः त्र्यक्षर्यै नमः दिव्यगन्धाढ्याय नमः सिन्दूरदर्गाञ्जिताय नमः उमायै नमः शैलेन्द्रतनयाय नमः नमः गन्धर्वदेविताय नमः विश्वगर्भाय नमः स्वर्णगर्भाय नमः अवरदाय नमः पार्वतीश्वर्यै नमः ज्ञानगम्याय नमः अपरिच्छेद्याय नमः ज्ञानदाय नमः सर्ववेदान्तसंवेद्याय नमः सत्यानन्दस्वरूपिण्यै नमः लोपामुद्राचिताय नमः ईरावतब्रह्माण्डमण्डलाय नमः अदृश्याय नमः दुष्टरहिताय नमः विघ्नात्रे नमः वेदवर्जिताय नमः योगिन्यै नमः योगदाय नमः योग्याय नमः योगानन्दाय नमः युगन्धराय नमः इच्छायुक्तज्ञानयुक्तक्रियायुक्तस्वरूपिण्यै नमः सर्वाधाराय नमः सुप्रतिष्ठाय नमः सहस्ररूपधारिण्यै नमः अष्टमूर्त्यै नमः अजाचैत्यै नमः लोकयात्राविदायिन्यै नमः। ओम रूपाय नमः निर्द्वैताय नमः वैदवर्जिताय नमः अन्नदाय नमः असुदाय नमः वृद्धाय नमः महाज्ञैक्यस्वरूपिण्यै नमः प्रात्यै नमः ब्राह्मण्यै नमः राम्यै नमः ब्रह्मानन्दाय नमः हरिप्रियाय नमः बालारूपाय नमः प्रात्सेनाय नमः भावाभाववर्जिताय नमः स्काराध्याय नमः शुभकर्यै नमः शोभनादुर्भाग नमः राजराजेश्वर्यै नमः राजदायिन्यै नमः राजवल्लभाय नमः राजकुमाय नमः राजपीठनिवेदितनिदासिताय नमः राजलक्ष्मी नमः भोजनाथाय नमः श्रीरङ्गवलयेश्वर्यै नमः साम्राजदायिन्यै नमः सत्यनन्दाय नमः सावर्णमेखलाय नमः दीक्षिताय नमः नैजमन्ये नमः सर्वलोकभयङ्कर्यै नमः सर्वाददात्यै नमः सावित्र्यै नमः सच्चिदानन्दरूपिण्यै नमः श्रीराधापरिच्छिन्नाय नमः सर्वगाय नमः सर्वमोहिन्यै नमः माय नमः मुख्यरूपिण्यै नमः सर्वबाधविनिर्मुक्ताय नमः साजोपतिव्रताय नमः सम्प्रदायेश्वर्यै नमः साधुवे नमः वयै नमः गुरुमण्डलरूपिण्यै नमः क्रोत्तीर्णाय नमः महाराज्याय नमः मायाय नमः मधुवत्यै नमः मह्यै नमः नमाम्बाय नमः उच्चकाराध्याय नमः पवनाङ्ग्यै नमः गुरुप्रियाय नमः सर्वचन्द्रेश्यै नमः दक्षिणामूर्तिरूपिण्यै नमः कनकायसमाराध्याय नमः शिवज्ञानप्रदायिन्यै नमः चित्कलाय नमः आनन्दगर्गाय नमः प्रेमरूपाय नमः प्रियङ्कर्यै नमः नापारायणप्रीताय नमः नन्दिविद्याय नमः गणेश्वर्यै नमः मिथ्याजगदिष्ठानाय नमः मुक्तदाय नमः मुक्तिरूपिण्यै नमः दास्यप्रियाय नमः हरिकर्यै नमः लज्जाय नमः अम्बाजवन्दिताय नमः भवदावदाविष्यै नमः महारण्यदवारणाय नमः दौर्भाग्यदौर्बाधूराय नमः राद्वान्द्रप्रभाय नमः भाग्याभ्यन्द्रिकाय नमः भक्तयुक्तके गणागणाय नमः रोगपर्वतदम्बोल्यै नमः उच्चदारुगुणारिकाय नमः महेश्वर्यै नमः महाकाल्यै नमः महाराजाय नमः महाजनाय नमः अपर्णाय नमः चण्डिकाय नमः चण्डमुण्डादिज्योतिन्यै नमः साक्षरात्मिकाय नमः सुदायिन्यै नमः सुवर्गदात्र्यै नमः सुभगाय नमः त्र्यम्बकाय नमः त्रिगुणात्मिकाय नमः सर्वावगुराय नमः शुद्धाय नमः गुलापुष्पनिमावृत्यै नमः ओजोवत्यै नमः विदुराय नमः यज्ञरूपाय नमः प्रियव्रताय नमः राजाध्याय नमः राजराय नमः पाणेसमप्रियाय नमः मात्यै नमः मेरुनिलयाय नमः मन्दारुतमप्रियाय नमः वीराराध्याय नमः विराट्रूपाय नमः विरयाय नमः विश्वदामुख्यै नमः प्रत्यग्रूपाय नमः परागाजाय नमः प्राणदाय नमः प्राणरूपिणे रसगानाय नमः रसदेवतये नमः पुष्टाय नमः पुरातनाय नमः पूज्याय नमः पुष्कराय नमः पुष्करेक्षणाय नमः रत्मै ज्योतिषे नमः रत्मै धाम्ने नमः परमाणवे नमः परात्पराय नमः आजास्ताय नमः आजान्द्रियै नमः परमद्रव्यवेदिन्यै नमः मूर्ताय नमः अमूर्ताय नमः अनितृप्ताय नमः मुनिमानसांसिकाय नमः सत्यव्रताय नमः सत्यरूपाय नमः सर्वान्तर्यामिन्यै नमः सत्यै नमः ब्रह्माण्यै नमः ब्रह्मण्यै नमः हिरण्यै नमः अरूपाय नमः विराट्टाय नमः सदवित्यै नमः प्रतिष्ठाय नमः प्रकटावृत्यै नमः प्राणेश्वर्यै नमः प्राणदात्र्यै नमः पञ्चायत्पीठरूपिण्यै नमः विशुङ्कुलाय नमः विविक्तस्थाय नमः वीरमात्रे नमः यत्प्रथमे नमः मुकुन्दाय नमः मुक्तिनिलयाय नमः मूलविग्रहरूपिण्यै नमः भावज्ञाय नमः भवरोज्ञै नमः भवचक्रप्रवर्तिन्यै नमः छन्दगम्भीराय नमः गणान्यस्ताय नमः सर्वदाय नमः नारायणपाय नमः अनन्ताय नमः अकान्ताय नमः कान्तार्थविग्रहाय नमः कार्यकारणनिर्मुक्ताय नमः कामकेतरङ्गिताय नमः कनकदारङ्गाय नमः लीलाग्रादारण्ये नमः अजाय नमः सेवनिर्मुक्ताय नमः मुक्ताय नमः अन्तरारण्ये नमः अन्तर्मुक्तमाराध्याय नमः बहिर्मुक्तदुर्लभाय नमः तैयै नमः नमः त्रिपुरमालिन्यै नमः रामाय नमः विराडम्बाय नमः आत्मारामाय नमः सुधासुत्यै नमः संसारभङ्गनिर्मग्नसमुद्धरणपण्डिताय नमः यज्ञप्रियाय नमः यज्ञकर्त्यै नमः विमानस्वरूपिण्यै नमः धर्माधाराय नमः इच्छाय नमः धनधान्यवर्धिन्यै नमः विप्रप्रियाय नमः प्ररूपाय नमः विश्वभ्रमणकारिण्यै नमः अयोनये नमः योनिर्लयाय नमः कूटस्थाय नमः प्ररूपिण्यै नमः प्रियगोष्ठे प्रियाय नमः वीराय नमः नैष्कर्म्याय नमः नारूपिण्यै नमः विज्ञानकरणाय नमः कल्याय नमः विदग्धाय नमः मैन्दवादनाय नमः सत्पादिकाय नमः सत्त्वमय्यै नमः सत्त्वमध्यस्वरूपिण्यै नमः कामकाय नमः तापत्रयनिवारिण्यै नमः हस्ताय नमः वाममुद्राय नमः अच्युताय नमः निरञ्जनार्गतमाराध्याय नमः चैतन्यगौतमप्रियाय नमः सौदाय नमः राजस्थाय नमः ऋणायत्यपाटलाय नमः दक्षिणादक्षिणाराध्याय नमः मुखाम्बुजाय नमः कौरणीकेवलाय नमः अनर्गैवल्यपदायिन्यै नमः गोत्रप्रियाय नमः श्रीमत्यै नमः हृदं नमः मनस्सन्यै नमः मानवत्यै नमः मंगलामूर्त्यै नमः विश्वमात्रे नमः जगद्धात्रे नमः विशालाक्ष्यै नमः रागिण्यै नमः प्रगल्भाय नमः परमोदाराय नमः परामोदाय नमः मनोन्यै नमः यमकेश्यै नमः विमानस्थाय नमः नमः वामकेश्वर्यै नमः पञ्चयज्ञप्रियाय नमः वेदमञ्जायिन्यै नमः पञ्चम्यै नमः भूतेश्यै नमः पञ्चसङ्ख्योपचारिण्यै नमः आकृत्यै नमः हसैश्वर्याय नमः शर्मदाय नमः सिंहायिन्यै नमः हराय नमः हरुदाय नमः कन्याय नमः ब्रह्मण्यै नमः ब्रह्मवर्धिन्यै नमः भवादीताय नमः नादीताय नमः नमः शिवाय नमः बन्धुगौतमप्रख्याय नमः बालाय नमः लीलाविनोदिन्यै नमः सुमङ्गल्यै नमः सुखकर्यै नमः सौराज्याय नमः स्वादिन्यै नमः स्वादिन्यचनप्रीताय नमः शोभनाय नमः युतमानदाय नमः मुदर्पणन्दुताय नमः पूर्वजाय नमः गुणाम्बिकाय नमः समुद्रासमाराध्याय नमः मंडलाय नमः दृष्टाय नमः दृष्टरहिताय नमः विघ्नाय नमः वेदवर्जनाय नमः।